अथ श्री पूर्णिमा चंद्र शांति स्तोत्रम्। पूर्णचंद्रं शशांकाभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं। पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चंद्रमंडलं। शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चंद्रदेवं नमोऽस्तुते। यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरम्। पूर्णचंद्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः। सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं। दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं। गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च। नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः। रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहम्। पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं। मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत्। नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया। गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे। शान्तये पूर्णिमा रात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतम्। पूर्णचन्द्रं शशांकाभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं। पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं। शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तुते। यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरम्। पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः। सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं। दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं। गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च। नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः। रजोगुणहरं दिव्यं
सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमारात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमारात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं
पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमा रात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां
चन्द्रकृपां सदा भजे शान्तये पूर्णिमारात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमारात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना
जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमा रात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमा रात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं पूर्णचन्द्रं शशाङ्काभं शीतलं शुभवर्चसं स्मरामि चेतसां नाथं शुभदं मोहमोचनं पूर्णिमायां समुत्पन्नं तेजस्विनं विभाकरं सर्वरोगहरं देवं नमामि चन्द्रमण्डलं शीतरश्मिं सुधाकरं सोमं सोमप्रदं शिवं प्रेमदं सौम्यरूपं च चन्द्रदेवं नमोऽस्तु ते यस्य दर्शनमात्रेण
मनः शान्तिं लभेन्नरः सर्वदुःखविनाशाय तं नमामि निशाकरं पूर्णचन्द्रप्रभायस्य हृदयं स्वच्छतां व्रजेत् सर्वपापहरं स्तोत्रं पठेत् श्रद्धान्वितो जनः सर्वक्लेशहरं देवं ज्योत्स्नाराशिं कलात्मकं स्नेहमयेन चित्तेन भक्त्या वन्दे निशापतिं दृग्गोचरं नयनानन्दं स्निग्धं सौम्यमनःकरं चन्द्रं हृदि निवासाय वन्दे पूर्णतया विभुं गगने सञ्चरन्तं तं शशधरं सुधाकरं मस्तकस्थं विभुं देवं नमामि नित्यमेव च नक्षत्राधिपतिर्नित्यं सोमो जीवस्य बन्धुना जीवनशुद्धिकरो देवो मे मनसि सदा स्थितः रजोगुणहरं दिव्यं सौम्यभावविवर्धनं सकलसन्तापनाशं च सोमदेवं नमाम्यहं पूर्णचन्द्रे हृदि ध्यानं जपं सोमस्य नामतः फलप्रदं भविष्यन्ति कर्मदोषविनाशनं मङ्गलप्रदपूर्णिमाया शुभशुद्धिविवर्धिनी एष स्तोत्रं पठेद्यस्तु तस्य श्रीः स्थिरा भवेत् नारीणां सौम्यदं कान्तिं पुरुषाणां मनोबलं ददाति चन्द्रः सदा भक्तानां हितकाम्यया गौरीशं चन्द्रचूडं च स्मृत्वा यः च जपेन्मुदा सोमपुष्टिं लभेत् पूर्णां चन्द्रकृपां सदा भजे शान्तये पूर्णिमारात्रौ चन्द्रस्तोत्रं विशेषतः शुभं कुर्यात् सदैवाय सर्वसिद्धिप्रदं मतं श्रीग्रहयामले तन्त्रे श्रीपूर्णिमाचन्द्रशान्तिस्तोत्रं श्रीचन्द्रार्पणमस्तु।